ॐ अथ स्वस्ति वाचनम् भद्रसूक्तम् हरिः ॐ नो भद्राः क्रतवो यन्तु विश्वतो दवदासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृदे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजूयतां देवाना गुंगरातिरभिनो निवर्तताम् देवाना गुंसख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रिदम् अर्जमणं वरुणगुं सोममश्विना सरस्वतीना सुभगामयस्करत तन्नो वातो मयो भुवातु बेखजन्तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मायो भुवस्तदश्विना शृणोतन्दिज्ञाजुवम् तमीशानं जगतस्तस्थु कस्पतिं धियं जिन्वमवसे उमहे वयं पूखानो जथा वेदसाम सद्वृदे रक्षिता पायुरदब्धः स्वस्ताये स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः